शुचिः। राजा दानवेन्द्रो महाबल सिद्धि बुद्धि सहिताय श्रीमद् महागणाधिपतये नमः। हरि ओम। दिव्यानां निहितस्य पुत्रिः सहस्रेण सतेन च त्रिदलं त्रिगुणाकारं त्रिनेत्रख्यो सूर्यो जायता। उर्वारुकमिव बन्धनान् मृत्युर्मुखीयमामृतात्। अत्र धूपदीपं दर्शयामि। हरि ओं महाविष्णवे नमः। श्रोत्रा तथा लोकान् कल्पयन्नः। नैवेद्यां दिग्जलिन आचमन्यं समर्पयामि। आचमनं दिग्मुखां दक्षिणाद्रव्यां समर्पयामि। हरि ओं हिरण्यवर्णां हरिणीं सुवर्णसहस्रजां चन्द्रां हिरण्यमयी लक्ष्मी जामि। ओं शुक्राय नमः आवाहयामि। शनिश्चराय नमः आवाहयामि। ओं राहुवे नमः आवाहयामि। कृत्वाय वाचविनाशकलित भगवान की जय। ग्रीवाय नमो नमो। यदन्नेनातिरोहति एतावानस्य महिमा तो जाययस च पुरुषः। पादो अस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादुर्व उदत पुरुषः पास्य न जायते। शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं पूजितो जयसुरासुरे सर्वविघ्नाहै तस्मै गणाधिपतये नमः। बोलो गणेश भगवान। आयुष्यमोग्रां प्रतिमोञ्च शुभ्रां गुलालं च चोवा चन्दनं अवीणुजितो देवा शान्ति प्रयस्य मे। जय गणेश देवा। माता जाकी पार्वती पिता गुर के मोदक भोग लगत है। ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। सर्वे भद्राणि पश्यन्तु। मा।